नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः तदच्छवृन्दावनदोदिदूरदो वनं यदस्त्वं खलु गो भगोकुलै कृदन्तरे भक्ततरद्रियाङ्गना कदम्बगानुग्रहणाग्रहं वहन् तदो निरिच्छाशर्णे वनांदरे किछोर लोगं शुष्दं त्रशाखुलं अदूरदो यत्न परांधि जान प्रदे यसर्जयोदी दिविया जनायदान। गेदेश अधो तेष्ट बिधाय देपिधं कुमार गेशोदन याधिशु प्रफु किञ्चित् अनादराखियो हि बालक समायुर्युक्तमिदं हि यज्जसु चिर अभक्ता खलु दे महीसुरा कथं त्वयिदै समर्प्यते निवेदयध्वं गृहिणी जनाय मां दिशेयुरन्नं करुणाकुलायि इति स्मिताद्रम् भवदेकादारजनम् ययाजिरे गृहीतनान्नि त्वयि सम्भ्रमाकुल चतुर्विधम् भोजनसम्भृगिह्यत चिरम् हृदत्वल्प्रविलोकनाग्रह स्वगैर्निरुद्ध अपि पूर्णमाययो विलोलपिञ्जञ्चिगुरे कपोलयो समुल्लसल्कुण्डलमार्जमीक्षिते निधाय बाहुं सुहृदं ससीमनि स्थितम् भवन्दम् समलोकयन् तदा च कालिल् गृहीतहस्तादैरेन यज्वना तदैव सञ्चिन्त्य भवन्दमञ्जसा विवेशकैवल्यमहो आदाय भोज्यान्यनुगृह्यता पुनः त्वदङ्गसङ्गस्पृहयोध्य विलोक्य विलोक्ययज्ञाय विसर्जयन्निम चकर्तभर्चून् अपिता स्वगर्हणान् निरूप्यदोषं निजमङ्गनाजने विलोक्यभक्तिम् च पुनर्विचारिभि प्रबुद्धतत्त्वैस्तमभिष्टुतोदिजै മരുൽപുരാധീശ നിരുന്ധിമേ ഗതാ സർവത്ര ഗോവിന്ദനാമസീർത്തനം ഗോവിന്ദ